व्याख्या मुद्रां करसरसियै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशविप्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतिशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सुहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते। एतस्मिन् महाभाष्यव्याख्याने मध्ये कार्यान्तरे व्यासक्तत्वात् व्यवधानं सञ्जातम्। अद्य दिनात् पुनः कार्यक्रमः प्रारभ्यते। अद्य चतुर्थाध्यायस्य प्रथमपादस्य चतुर्थान्निकस्य तत्रापि अतइय इति सूत्रस्य पूर्वं व्याख्यानं भवति। अनन्तरं यथा प्राप्तं सूत्राणां व्याख्यानं भविष्यति। पूर्वम् अतइय इति सूत्रविषये काशिकाग्रन्थे कीदृशः विचारः समागतः तद्विषये उच्यते। तस्यापत्यम् इत्येव, अर्थात् तस्यापत्यम् इति सूत्रं पूर्णम् अनुवर्तते अतइ इति सूत्रे। तेन एतस्य अर्थः भवति अकारान्तात् प्रातिपदिकात् षष्ठ्यन्तात् इय प्रत्ययः भवति अपत्यार्थे। एतत् सूत्रम् अण् प्रत्ययस्य अपवादसूत्रं वर्तते। यथा अत्र प्रयोगः भवति दाक्षी इति। दक्षस्य अपत्यं पुमान् इति विग्रहे दक्ष शब्दात् अकारान्तात् प्रातिपदिकात् अत्र इय प्रत्ययस्य प्राप्तिः भवति। तस्यापत्यम् इति नारायण अण् प्रत्ययस्य प्राप्तिर्भवति तस्यापत्यम् इति सूत्रात्। किन्तु तत्प्राप्तं यत् अण् प्रत्ययं तत्प्राप्तः यः अण् प्रत्ययः तं प्रवाद्य अनेन सूत्रेण अत्र इय प्रत्ययः भवति। तेन स्वरूपं भवति दक्ष इय इति। इय इत्यत्र यकारस्य तत्र हलन्तमिति सूत्रेण इति संज्ञायां जातायां तस्लोप इति लोपे दक्ष अ इत्यवस्थायां वा संज्ञायां सत्याम् अत्र यस्येति सूत्रेण ख घटकस्य अकारस्य लोपे आदिवृद्धौ सत्यां दाक्षी इति स्वादिकार्ये सति दाक्षी इति रूपं सिद्ध्यति। अत्र तपर्करणं किमर्थं वर्तते? तपर्करणं न स्यात् तर्हि किं स्यात्? एतद्विषये उच्यते। तपर्करणं चेत् न स्यात् तत्र आकारान्तादपि इय प्रत्ययस्य स्थितिर्भवेत्। यथा शुभञ्जाः कीलालपाः। अत्र इय प्रत्ययः न भवेत् इति कृत्वा अत्र तपर्करणं कृतम्। एवम् अग्रे तत्र कथितं वर्तते कथं प्रदीयतां दाशरथाय मैथिली। अत्र दाशरथाय इति कथं जातम्? दाशरथये इति स्यात्। यतोहि तत्र एकः अपरोऽपि श्लोकः वर्तते यत्र दाशरथी इति प्रयोगः सञ्जातः। शैष दाशरथी रामः। अत्र दाशरथी इति वर्तते। तत्र सन्धौ सत्यां दाशरथी रामः इति जायते। अत्र दाशरथी। किन्तु अत्र प्रदीयतां दाशरथाय मैथिली। अत्र दाशरथा इति प्रयोगः कथं सञ्जातः? यद्यपि अत्र दाशरथये मैथिली एवं प्रदीयतां दाशरथये मैथिली इति स्यात्। दाशरथा इति कथं जातम्? तद्विषये उच्यते शेष विवक्षाया भविष्यति। अत्र शेष विवक्षा
दशरथे भवः दाशरथः तस्मै दशरथ कुले भव इत्यर्थः। दशरथ कुले भव दाशरथः तस्मै दाशरथः एवं रूपेण तत्र साधनं करणीयम्। इत्थं व्याख्यानम् एतस्य काशिका ग्रन्थे सञ्जातं वर्तते। अग्रे तावत् भाष्यग्रन्थे कीदृशः अत्र विचारः भवति वयम् अत्र स्मरामः, विचारयामश्च। इयः वृद्धा वृद्धाभ्यां फिय फिनौ विप्रतिषेधेन, अत्र प्रथमं वार्तिकम् अत्र वर्तते। इयः वृद्धा वृद्धाभ्यां फिक् फिनौ भवतः विप्रतिषेधे, अर्थात इय प्रत्ययम् अत्र प्रबाध्य अत्र विप्रतिषेधेन वृद्धात् अवृद्धात् च फिय प्रत्ययः फिन् प्रत्ययः इत्येतौ अत्र भवतः इति अत्र उच्यते। किन्तु विप्रतिषेधः कुत्र भवति? अन्यत्र लब्धावकाशो एकस्मिन् युगपत् प्रवृत्तिः विप्रतिषेधः। अत्र विप्रतिषेधः कथं भवितुमर्हति? किन्तु अत्र भवति। यथा तत्र अतै इत्यस्य अवकाशः वर्तते दाक्षिः प्लाक्षि इत्यत्र। दक्षस्य अपत्यं पुमान् दाक्षी, प्लक्षस्य अपत्यं पुमान् प्लाक्षी इति जायते। एवं फिय इति सूत्रस्यापि तत्र वर्तते। यदा अत्र तस्य अयं तादायिनिः, यस्य अयं यादायिनिः इति भवति। एवं उभयत्र अत्र तापसी शब्दात् एवं सम्मितिक शब्दात् अत्र उभयोः प्राप्तिर्भवति। ये प्रत्ययस्य प्राप्तिर्भवति, एवं फिय इति प्रत्ययस्य प्राप्तिः भवति। तर्हि अत्र कथं स्यात्? अत्र किं स्यात्? उभयोः प्राप्तिः अत्र भवति। एवं फिय इति विषये जायते। एवं फिनः अवकाशः त्वचायिनिः सृचायिनिः इति वर्तते। त्वक् शब्दात् सृच शब्दात् तत्र फिन् प्रत्ययस्य त्वचायिनिः सृचायिनिः, ये इत्यस्य अवकाशः दाक्षिप्लहति इति अस्त्येव। यह च उभयं प्राप्नोति, ग्लुचुकायिनिः ग्लुचुकायिनिः अत्र। एवं ग्लुचुकायिनिः इत्यत्र फिन् प्रत्ययः एव स्यात्, ये प्रत्ययः न स्यात्। एवं तत्र तापसायिनिः इत्यत्र सम्मितिकायिनिः इत्यत्र फिय प्रत्ययः एव स्यात्, फिन् प्रत्यय तत्र इय प्रत्ययः न स्यात् विप्रतिषेधात्। अनयोः अत्र एवं रूपेण अयं तत्र विचारः करणीयः यत् इयः विप्रतिषेध फियाभ्यां फिनो विप्रतिषेधेन अत्र प्रवर्तेते इति एवं रूपेण अत्र कश्चन विचारः तत्र वार्तिककारेण अत्र विहितः, यस्य व्याख्यानं भगवता भाष्यकारेण अपि कृतं वर्तते। अत्र प्रश्नः पुनः प्रश्नस्य उपरि प्रश्नः भवति। यह कस्मात् न भवति? दाक्षिः प्लाक्षी अत्र दक्ष इति शब्दात् प्लक्ष इति शब्दात् अत्र अवृद्धात् फिय प्राप्नोति। एकसमानतया अवृद्धं वर्तते, अवृद्धत्वात् तत्र स्यात्। अत्र उच्यते बहुलवचनात्, बाहुल्यकात् अत्र न भवति। प्राचाम् अवृद्धात् इत्यत्र पाठः इति नागेशभट्टः कथयति। प्राचाम् अवृद्धात् इति पाठः वर्तते, अतः अत्र न भवति। एवं रूपेण तत्र समाधानं कथञ्चित् कृतं वर्तते। भाष्यकारः अग्रे तत्र वार्तिकम् उद्भाव्य कथयति तद्राजश्चेयः भवति विप्रतिषेधः। तद्राजस्य अवकाशः ऐक्ष्वाकः इत्यत्र राजस्य अवकाशः वर्तते। इयः तत्र दाक्षिः प्लाक्षी तत्र वर्तते। इह उभयं प्राप्नोति। पाञ्चालः वैदेयः वैदर्भः अत्र राजस्यापि प्राप्तिर्वर्तते। एवं तत्र
इय प्रत्यापत्यार्थक इय प्रत्यस्यापि यत्र प्राप्तिर्वर्तते। तो अनेन ज्ञायते, ते भाष्यकारेण अत्र किमपि समाधानं न दत्तम्। अनेन ज्ञायते यत् वृद्ध विषये अवृद्ध विषये यत्र इयः अपि प्राप्तिर्वर्तते, फिय फिनौ इत्यनयोः अपि प्राप्तिर्वर्तते, तत्र विप्रतिषेधेन फिय पिनौ एतौ प्रत्ययौ भवतः। एवमेव यत् तद्राजसंज्ञकानां प्रत्ययानां प्राप्तिर्वर्तते अथ च इय प्रत्ययस्य प्राप्तिर्वर्तते, तत्र विप्रतिषेधेन तद्राजसंज्ञक प्रत्ययानां विधानं भवति। अर्थात एते प्रत्ययाः तद्राजसंज्ञकाः फिय फिन प्रत्ययौ च एते सर्वेपि विप्रतिषेधेन इय प्रत्ययं प्रबाध्य भवन्ति इति अनेन सुस्पष्टं जायते। तो इत्थं भगवता भाष्यकारेण अत्र विचारः अत्र कृतः वर्तते। अत्र पाञ्चाला वैदेह वैदर्भा इत्येतद्राजविषये क्षत्रियादय इति सूत्रेण अत्र जनपदशब्दः क्षत्रियादय इति इत्यनेन अयप्रत्ययस्य प्राप्तिर्भवति। स च प्रत्ययः तेन पाञ्चालः वैदेहः वैदर्भः इति रूपेण जायते। तो इत्थं व्याख्यानम् अत्र अतः इति सूत्रस्य भाष्य विषये वर्तते। अग्रे सूत्रं वर्तते बाह्वादिभ्यश्च। अत्र वार्तिकमस्ति, क्षम्यतां, तत्र पूर्वं काशिकाग्रन्थः, काशिकाग्रन्थे अत्र विचारः भवति बाह्वादिभ्यश्च इति सूत्रे बाहु इत्येवमादिभ्यः शब्देभ्यः अपत्ये इय प्रत्ययः भवति। बाहुवादि शब्दाः एते ये सन्ति तत्र केते सन्ति ते बाहु, उपबाहु, विवाकु, शिवाकु, बटाकु, उपबिंदु, वृक, चुडाला, मूषिका, बलाका, भगला, छगला, ध्रुवका, धुवका, सुमित्रा, दुर्मित्रा, पुष्करत, अनुहरत, देव शर्मन, अग्नि शर्मन, कुनामन, सुनामन, पंचन, सप्तन, अष्टन, अमितौजस सलोपश्च, उदंचु, शिरस, सराविन, क्षेम वृद्धिन, श्रृंखलातोदिन, शरनादिन, नगर मर्दिन, प्रकार मर्दिन, लोमन एवं तत्र अजिगर्त, कृष्ण, सलक, युधिष्ठिर, अर्जुन, सांब, गद, प्रद्युम्न, राम, उदंकः, उदंकः संज्ञायां संभूयोऽम्भसो सलोपश्च बाह्वादि प्रभृतिषु येषां दर्शनं गोत्रभावे लौकिके ततोऽन्यत्र तेषां प्रतिषेधः बाहुर्नाम कश्चित् तस्यापत्यं बाहवः संबंधि शब्दानां च तत्सदृश प्रतिषेधः संज्ञा श्वशुरस्यापत्यं श्वासुरी चकारोनुक्त समुच्चयार्थ आकृति गणतामस्य बोधयति जाम्भिः ऐन्द्र शमिः आज धेनभिः आज बन्धभिः औडलोमिः एवं रूपेण तत्र अयं ग्रन्थः वर्तते। अत्र विचारः करणीयः अस्ति। कीदृशः विचारः करणीयः वर्तते अत्र उच्यते तावत्। पूर्वम् अत्र बाह्वादिभ्यश्च इति सूत्रस्य इय प्रत्ययार्थं कथम् अत्र एतस्य उपदेशः वर्तते एतस्मिति विषये तत्र काशिका ग्रंथकारः कथयति अनकारार्थम् आरम्भः। अर्थात एतस्मिन् बाह्वादिगणे ये शब्दाः पठिताः सन्ति ते अकारान्ताः न सन्ति इति कृत्वा तेषां ग्रहणम् अत इति सूत्रेण न स्यात् इति कृत्वा अत्र बाह्वादिभ्यो सूत्रं पठितम्। किन्तु एवं दृश्यते केचन शब्दाः अकारान्ताः अपि सन्ति, यथा अजिगर्त शब्दः, कृष्ण शब्दः, सलग शब्दः, युधिष्ठिर शब्दः, अर्जुन शब्दः, सांब शब्दः, गद शब्दः, प्रद्युम्न शब्दः, राम शब्दः एवं उदंक शब्दः। तर्हि एतेषां तु तत्र स्वयमेव स्यात्, तर्हि एतेषां कथम् उचितं वर्तते? क्वचित् बाधक बाधनार्थ इत्युक्तं, क्वचित् अन्येषां प्रत्ययानां प्राप्तिर्भवति तेषां बाधा स्यात्। तो बाधक बाधनार्थम् अत्र एतेषां तत्र गणना कृता वर्तते। यथा अस्माभिः पूर्वमेव उक्तं बाहु उबाहु इत्यादि एते शब्दाः उपबिन्दु यावत् एते सर्वेपि शब्दाः तावत्
उकारान्तः वर्तते एवं वृक् शब्दः अपि यद्यपि अकारान्तः वर्तते तन्तु बाधकबाधनार्थं तस्य पृथक्तया पाठः वर्तते। चुडाला मूषिका बलाका भगला छगला ध्रुवका धूवका सुमित्रा दुर्मित्रा एते सर्वेपि शब्दाः दीर्घ आकारान्तः सन्ति इति कृत्वा एतेभ्यः प्राप्तिर् न स्यात् एतदर्थम् एतस्य पाठः। एवं पुष्कर सत अनुहर देवशर्मन अग्निशर्मन कुनामन सुनामन पंचन सप्तन अष्टन अमित एवं रूपेण अमित उजस शब्दः उदन शिरस शब्दः शराबीन शब्दः क्षेम वृद्धिन शब्दः शंकला तोदिन शब्दः खरनादिन शब्दः नगरवर्दिन शब्दः प्रकारवर्दिन लोमन एते सर्वेपि शब्दाः तत्र हलन्तः शब्दाः सन्ति। उद्दंचु शब्दः उकारान्तः अजीगर्त कृष्ण सलक युधिष्ठिर अर्जुन साम गद प्रद्युम्न राम एते सर्वे अकारान्तः किन्तु बाधक बाधनार्थः एतेषां पृथक्तया पाठः वर्तते। एवं तत्र संज्ञायामेव उदङ्क शब्दस्य प्रयोगः स्यात्। एवं तत्र सम्भूय शब्दः एवं तत्र उम्भ शब्दः अत्र सकार लोपार्थम् अत्र पाठः वर्तते। तो बाह्वादि प्रभृति येषां दर्शनं गोत्र भावे तत्र लौकिके ततोपि अन्यत्र तेषां प्रतिषेधः भवति एतदर्थम् एतेषां विचारः अत्र आगतः। अत्र कस्यचित् नाम बाहुः वर्तते अत्र प्रयोगः दर्शितः वर्तते। कथम् अत्र एतस्य प्रयोगः भवति बाह्वादिगण पठितानां यदा कस्यचित् नाम बाहुः इति भवति तस्य अपत्यं यत् वर्तते तत्र किं स्यात् तत्र बाह्वादिभ्यश्च इति सूत्रेण अत्र इय प्रत्ययस्य प्राप्ति स्यात् बाहवः इति प्रयोगः स्यात्। तत्र तो संबंधी शब्द अत्र बाहवीः इति प्रयोगः करणीयः। अतः अत्र अत इय इति अनेन अत्र कारणम् एतस्य बाहूनां कश्चित् एवं तत्र प्रयोग बाहवीः इति प्रयोगः भवति तस्य। एवं संबंधी शब्दानां तत् सदृशात् प्रतिषेधः भवति। संबंधी शब्दाः तत् सदृश विषये तत्र प्रतिषेधः भवति। यथा संज्ञा ससुरस्य अपत्यम् अत्र श्वासुरिः इति भवति। तत्र संज्ञा ससुरस्य अपत्यं श्वासुरिः। अत्र प्रश्नः भवति बाह्वादिभ्यस्य तत्र चकारः किमर्थः कृतः वर्तते। अत्र उच्यते चकारः अनुक्त समुच्चयार्थः अतएव अत्र चकारः कृतः येषाम् अत्र गणना न वर्तते किन्तु तादृशः प्रयोगः दृश्यते तेषामपि अत्र गणपाठे प्रयोगः स्यात् एतदर्थम् अनुक्त समुच्चयार्थम् अत्र चकारस्य पाठः भवति। अतएव उच्यते आकृति गणताम् अस्य बोधयति। अस्य अर्थात् बाह्वादिभ्यस्य इति सूत्रस्य गणसूत्रस्य आकृति गणतां बोधयति अर्थात् एते बाह्वादि शब्दाः आकृति गणाः वर्तन्ते। तेन जम्बु शब्दात् इंद्र शम शब्दात् अजधेनु शब्दात् अजबंधु शब्दात् उडुलोम शब्दात् तापि इय प्रत्यय कृते सति जाम्बिः ऐन्द्र शमिः आजधेनभिः आजबान्धभिः औडलोमिः इति प्रयोगाः भवन्ति। एवं रूपेण अत्र विचारः अत्र संजातः एतस्मिन् तत्र अत इय इति सूत्र विषये तत्र काशिका ग्रन्थे। अत्र वयं भाष्यदृशा अत्र विचारं कुर्मः। बाह्वादि प्रभृतिषु येषां दर्शनं गोत्रभावे लौकिके ततो अन्यत्र तेषां प्रतिषेधः। अत्र वार्तिककारः वदति कथयति बाह्वादि प्रभृतिषु येषां दर्शनम् अर्थात यत्र बाह्वादि प्रभृति ये शब्दाः सन्ति यत्र ये प्रत्यय दृश्यते तत्र गोत्र भावे लौकिके अत्र गोत्र विषये लौकिके प्रयोग ततो अन्यत्र तेषां ततः अर्थात तत्र लोक भिन्न स्थले गोत्र भिन्न स्थले च तत्र तेषां प्रतिषेधः भवति। बाह्वादि प्रभृति येषां दर्शनं गोत्र भावे लौकिके ततो अन्यत्र तेषां प्रतिषेधो वक्तव्यः। यथा बाहोरपत्यं बाहवी इति भवति यो हि बाहुर्नाम बाहवः तस्य भवति अर्थात बाहोः अपत्यं बाहवी किन्तु यो हि बाहुर्नाम कस्यचित् बाहु इति नाम वर्तते तर्हि तस्य बाह्वादिगणे पाठः नास्ति तर्हि अन्यत्र तस्य तत्र बाहवः इति प्रयोगार्थात् तत्र अण् प्रत्ययः भवति इत्यर्थः।
एवं नडस्य अपत्यं नाडायनः अत्र भवति। अत्र यद्यपि नड शब्दः तादृशः वर्तते किन्तु अत्र ढक् प्रत्ययः कृते सति अत्र नाडायनः प्रयोगो भवति। यो हि नडः नाम नाडिः तस्य, यस्य नड नाम तस्य नाडिः इति भवति, किन्तु यदा नडः सामान्यः वर्तते तस्य नडस्य अपत्यं नाडायनः इति रूपेण जायते। अग्रे तावत् उच्यते, अत्र क्षम्यताम्, अत्र कैयटग्रन्थः अपि अस्माभिः द्रष्टव्यः वर्तते। कैयटः कथयति गोत्रभाव इति विषये संज्ञाकार्यत्वे आदिपुरुषत्व इत्यर्थः। संज्ञाकार्यत्वे तत् आदिपुरुषत्वं तस्य भवति इति गोत्रभाव इत्यस्य तात्पर्यम्। एतच्च स्मृतिशास्त्रस्य अर्थतः अनादित्वात् अनाद्यर्थाभिधायि ग्रहणस्य न्यायत्वात् लभ्यते। यत्तु कार्यं विशिष्ट स्वरूप उपादाने न विधीयते किन्तु प्रकारान्तरेण यथा अत इति तदा तत् इदानीन्तनार्थाभिधानेऽपि भवति यथा दैवदत्तिः। तात्पर्यमिदमस्ति यत्र प्रकृताभिप्रायः अर्थः वर्तते, अर्थात् गोत्र इत्यस्य प्रकृतिभाव प्रकृताभिप्राय यस्य भवति, यथा लोकविहिते आदिपुरुषत्ववत् येषां दर्शनम् इति। लोक इत्यस्य तात्पर्यं तत्र नागेशः कथयति। एवं अत्र कथयति गोत्रभाव इत्यस्य प्रकृताभिप्राय, लोकभाव अर्थात् प्रकृतिभिप्राय, प्रकृतिदृष्ट्या जैसे तथा ज्ञानं क्रियते। शब्दतस्तु सादिः अत्र वर्तते, अर्थात् अनाद्यर्थाभिधायित्वं बाह्वादिग्रहणस्य न्यायत्वात् लभ्यते इति तत्र स्वरूपं वर्तते। अर्थात् अनाद्यर्थाभिधायित्वं यत्र बाह्वादिग्रहणस्य ग्रहणं वर्तते तत्र तेषां पाठः तर्हि तेषां तत्रैव प्रत्ययः भवति। यदा तेषां तथा स्थितिर्भवति किन्तु तद्भिन्नेषु अर्थेषु तस्य न भवति। अतएव अत्र नडस्य अपत्यं नाडान इति जायते। यो हि नडो नाम इति विषये तत्र नाडिः इति भवति एवं रूपेण व्याख्यातम् अत्र। अग्रे तावत् विचारः भवति सम्बन्धि शब्द प्रत्ययानां च तत्सदृशात् प्रतिषेधः। सम्बन्धि शब्द प्रत्ययानां, सम्बन्धि शब्द प्रत्ययाः ये सन्ति प्रत्ययानां च तत्सदृशात् प्रतिषेधः वक्तव्यं। यथा श्वशुरस्य अपत्यं श्वशुर्यः इति भवति। श्वशुरत्वं श्वशुर्यः त्रियत् प्रत्ययः भवति। किन्तु कश्चन एवं भूतः जनः यस्य श्वशुरः इति नाम वर्तते, तर्हि श्वशुरस्य अपत्यं पुमान् श्वासुरिः इति जायते, अर्थात् अत इति प्रत्ययः भवति। अत्र सम्बन्धि शब्दः अत्र अयमपि न्यायत् अनुन्यायानुवादः अर्थः वर्तते। आदिमत्वात् तत्र संज्ञायाः स्वरस्य सम्बन्धोपाधिकस्य तु अनादित्वात् तद्ग्रहणस्य न्यायत्वात्। तात्पर्यम् इत्थमस्ति इति अत्र कैयटग्रन्थस्य, यत् यदा सा संज्ञावाची भवति तर्हि तस्मिन् विषये सा आदिमत् भवति। अतः उच्यते आदिमत्वात् संज्ञायाः, संज्ञा यस्य तस्मिन् विषये सा आदिमत्वं जायते, तर्हि तस्य आदिमत्वस्य तत्र पाठः स्वीक्रियते। फलतः अत्र श्वासुरिः इति भवति। श्वशुरस्य सम्बन्धोपाधिकस्य तु अनादित्वात् तद्ग्रहणस्य न्यायत्वात् इति कैयटः कथितवान्। अग्रे तावत् उच्यते प्रत्ययग्रहणेन नार्थः। अत्र प्रत्ययग्रहणस्य आवश्यकता नास्ति। प्रत्ययग्रहणेन नार्थः, प्रत्ययग्रहणस्य किमपि प्रयोजनं नास्ति। सम्बन्धि शब्दानां तत्सत्सात् प्रतिषेधः इत्येव। सम्बन्धि शब्दानां तत्सत्सात् प्रतिषेधः करणीयः इत्येव कथनीयः। तेन किं स्यात्, इदमपि सिद्धं भवति मातृपितृभ्यां स्वसा इति सूत्रं वर्तते। तेन मातृश्वसा पितृश्वसा अन्या मातृस्वसा इति जायते। अत्र मातृशब्दः कीदृशः वर्तते, क्रियावाची, अत्र जननीवाची नास्ति। तेन मातृपितृभ्यां स्वसा इत्यत्र षत्वं न भवति। यद्यपि अत्र क्रियाशब्दार्थोऽपि नित्यः, तथापि तत्र सः प्रसिद्धतरः वर्तते। सम्बन्धि लक्षणः अर्थः अत्र उच्यते।
अतः तस्यैव अत्र ग्रहणं भवति। एवं रूपेण अत्र न कैयटः व्याख्याति। सः अत्र हरिकारिकामपि तत्र प्रयच्छति। अभिव्यक्तपदार्था ये स्वतंत्रा लोक विश्वतः शास्त्रार्थः तेषु कर्तव्यः शब्देषु न तदिक्तेषु। अर्थात ये एवं भूता शब्दः अभिव्यक्त पदार्थः येषां तत्र संज्ञात्वेन कुत्रचित् तत्र प्रसिद्धिः वर्तते यत् अयं शब्दः एतदर्थस्य बोधकः। अभिव्यक्ताः पदार्थाः अनेन इति यैः ते अभिव्यक्तपदार्थाः कथं स्वतन्त्राः लोक स्वतन्त्रेण तदर्थबोधकाः लोकविश्रः लोकविख्याताः तेषु शास्त्रार्थः करणीयः तेषु तत्र शास्त्रचिन्ता करणीया के तदुक्तिषु शब्देषु न कर्तव्यः तदिक्षत स्वतन्त्रतया ये शब्दः तत्रैव कार्यं करणीयम् अन्यत्र न करणीयम्। एवं रूपेण तदुक्तिषु अर्थात् तत्सदृशेषु तदुक्तिषु शब्देषु न कर्तव्यः तदुक्तिषु इत्यस्य तत्सदृशेषु इत्यर्थः। एवं रूपेण भाष्यग्रन्थे एतस्य सूत्रस्य विषये विचारः वर्तते। एतस्य सूत्रस्य तदेव तात्पर्यं वर्तते। ये शब्दाः स्वतन्त्ररूपेण तत्तदर्थवाचकत्वेन वर्तन्ते तत्सदृशाः न सन्ति तत्र तेन रूपेण ते विख्याताः तेभ्यः बाहुवादिभ्यश्च इति सूत्रेण तत्र कार्यम् अर्थात् इयं प्रत्ययः भवति। ये तत्र आद्यमत्वं येषु नास्ति तत्र इयं प्रत्ययः न भवति। एवं रूपेण एतस्य व्याख्यानम् अत्र सञ्जातम्। अग्रे तावत् सूत्रं वर्तते सुधातु रकञ्च। सुधातु रकञ्च इति सूत्रविषये तावत् अयं काशिकाकारः कथयति। सुधातु शब्दात् अपत्ये इय प्रत्ययः भवति। सुधातु शब्दात् अत्र इय प्रत्ययः भवति अपत्यार्थे किन्तु अन्यदपि कार्यं भवति तत्संयोगेन तस्य अकङ् आदेशः भवति। अकङ् तस्य भवति किन्तु अकङ् कीदृशः वर्तते ङित वर्तते अतः अन्त्यस्य स्थाने भवति। तेन सुधातु इति शब्दः तस्य अपत्यार्थे इय प्रत्ययः अकङ् इति ङित अन्त्य तत्र आदेशः तु उकारस्य स्थाने अत्र अकङ् इति भवति। तत्र अक् इति अवश्येत सुधा तत्र सुधातक इति शब्दः संजायते। सुधातक इति शब्दात् इय प्रत्यय आदिवृद्धौ सौधातकिः इति रूपं भवति। एवं रूपेण अत्र विचारः तत्र काशिकाकारेण विहितः वर्तते। अग्रे तावत् व्यास वरुण निषाद चण्डाल बिम्बानाम् इति वक्तव्यम्। अर्थात् अत्रापि इय प्रत्ययः भवति अकङ् इति अन्त्यादेशोऽपि जायते। तेन अत्र व्यास शब्दात् वैयासिकी इति भवति। अत्रापि आदिवृद्धिः भवति अकङ् इति आदेशः भवति। एवं वरुड इति स्यात् वारुडकिः इति भवति। निषासात् नैषादिकिः इति भवति। चण्डाल शब्दात् चाण्डालकिः इति भवति। बिम्बशात् बैम्बकिः इति भवति। अत्र सर्वत्र अत इति सूत्रेण नारायण सुधातुरकञ्च इति सूत्रेण अत्र अकङ् इति आदेशः अथ च तत्र इय प्रत्ययो भवति। तेन एते प्रयोगाः सिद्ध्यन्ति। एवं रूपेण एतस्य व्याख्यानम् अत्र काशिकाकारेण विहितमस्ति। पश्यामस्तावत् वयं भाष्यग्रन्थं किं तत्र उक्तं वर्तते। अत्र सुधातृव्यसनयोरिति वक्तव्यं क्षम्यतां सुधातृव्यासयोः इति तत्र कथनं वर्तते। सुधातृव्यासयोः सुधातृ शब्दात् व्यास इति शब्दात् अत्र इय प्रत्ययः भवति अपत्यार्थे अकङ्च इति अकङ् इति आदेशः भवति। सूत्रं तु सुधातु अर्थात् सुधातृ शब्दात् तत्र प्रत्ययः अकङ् आदेशः किन्तु अत्र वार्तिकारः कथयति सुधातृव्यासो इति वक्तव्यं। तेन सौधातिकी वैयासिकी सुखः इति अनयोः प्रयोगयोः सिद्धिः स्यात्। किन्तु भाष्यकारः कथयति अत्यल्पम् इदमुच्यते। भवतः कथनम् अल्पं वर्तते। तर्हि किं करणीयम्। अत्र अन्ये अपि एवं भूताः शब्दाः यत्र अकङ् इष्यते इय प्रत्ययः अपि इष्यते
किंतु इ प्रत्ययस्य विधानार्थम अकंग इति आदेशस्य विधानार्थम किमपि अन्य सूत्रम नास्ति। अरे अनेनैव सर्वं साध्यं भवति। अतः सुधा त्रिव्यास व्यास वरुड निषाद चांडाल बिंबानाम एवं रूपेण वक्तव्यम, अर्थात येषां समेषामपि ग्रहणं करणीयम्। तेन सुधात्रि शब्दात् सौधातिकी, व्यास शब्दात् वैयासिकी, वरुड शब्दात् वारुडकी, निषाद शब्दात् नैषादिकी, चंडाल शब्दात् चांडालिकी एवं बिंब शब्दात् वैम्बकी इति एते शब्दाः सिद्ध्यन्ति। अनेन सूत्रेण इय प्रत्यय अकंग इति आदेशे च कृते सति। प्रश्नः भवति तर्हि एवं भूतं सूत्रं पृथक्तया करणीयं। सुधा त्रिव्यास वरुड निषाद चंडाल बिंबानामकं च एवं सूत्रं स्यात् तर्हि वक्तव्यम् उच्यते न वक्तव्यम्। तर्हि कथम् एतेषां प्रयोगस्य सिद्धिः स्यात्? प्रकृत्यन्तराणि एव एतानि, अर्थात व्यास शब्दात् तत्र अकंग इ कृते वैयासिक इति नास्ति, अपितु व्यासक इति शब्दः, निषादक इति शब्दः, वरुडक इति शब्दः, चंडालक इति शब्दः, बिंबक इति शब्दः एवं भूतः एते शब्दाः सन्ति। तेभ्यः सर्वेभ्यः अतैति इति प्रत्यये कृते सति वैयासकी, वारुडकी, नैषादकी, चांडालकी, वैम्बकी इति प्रयोगाः भवन्ति। केवलं सुधातुरकं च इत्येव सूत्रं करणीयम्। तर्हि कथं स्यात्? तो एतस्य तत्र व्यास एव व्यासकः, वरुड एव वरुडकः, निषाद एव निषादकः, चंडाल एव चंडालकः, बिंब एव बिंबकः। अर्थ स्वार्थे कन प्रत्यय, कन प्रत्ययान्तात् अत्र अनेन सूत्रेण अर्थात अतई इति सूत्रेण अत्र इय प्रत्यय कृते सति एते प्रयोगाः स्वतः सिद्धन्ति। तदर्थम् एतस्य विशालस्य वार्तिकस्य अथवा सूत्रस्य करणस्य आवश्यकता अत्र नास्ति। एवं रूपेण एतस्य व्याख्यानं संजायते। अग्रे तावत् ग्रन्थः वर्तते गोत्रे कुञ्जादिष्फै। तो गोत्रे कुञ्जादिभ्यष्फै इति सूत्रं वर्तते। एतस्य सूत्रस्य विचारः अत्र काशिका ग्रन्थे वर्तते। तस्यापत्यम् इति, अर्थात् तस्यापति इति सम्पूर्णं सूत्रम् अनुवर्तते। अर्थः भवति एतत्सूत्रस्य गोत्रसंज्ञके अपत्ये वाच्ये, गोत्रसंज्ञके अपत्ये वाच्ये कुञ्जादिभ्यः अर्थात् कुञ्जादि गणपठितेभ्यः शब्देभ्यः स्फै इति प्रत्ययः भवति। अर्थात् पूर्वं चकारः अनन्तरं फकारः अकारः यकारः एवं रूपेण स्फै इति प्रत्ययः भवति। अयं प्रत्ययः स्फै प्रत्ययः अतै इति सूत्रात् सूत्रेण प्राप्तस्य इय प्रत्ययस्य अपवादः वर्तते। अत्र यः चकारः स्फै इत्यत्र यः चकारः वर्तते किं तत्र तस्य प्रयोजनं किम् अस्ति? अत्र चकारः विशेषणार्थः, अत्र विशेषणार्थः भवति येन तस्यैव ग्रहणं स्यात् अन्यस्य ग्रहणं स्यात्। कुत्र एवं स्थितिः वर्तते? व्रातस्फयोरस्त्रियाम्। तो व्रातस्फयोरस्त्रियाम् इत्यत्र स्फै इत्यस्य ग्रहणं स्यात्। एतदर्थम् अत्र तत्र चकारः कथितः वर्तते। यकारः अत्र वृद्ध्यर्थादिवृद्ध्यर्थः यकारः स्फै इत्यत्र वर्तते। प्रयोगः अत्र कुञ्जस्य अपत्यं पुमान् कौञ्जायन्यः इति रूपं भवति। स्फै प्रत्ययकृते सति एवं तत्र कौञ्जायन्यौ कौञ्जायन्यः कौञ्जायनाः एवं रूपेण स्फै प्रत्यय अत्र भवति। वृद्धायन्यः वृद्धायन्यौ वृद्धायनाः एवं रूपेण अत्र वर्तते स्वरूपम्। अत्र कौञ्जान्यः इति प्रयोगः कथं भवति? अत्र एवम् अस्ति। कौञ्जान्यः इत्यत्र
कुंज शब्दात् पूर्वम् स्फय प्रत्यय कृते कौञ्जायनो इति भवति। अनन्तरम् अत्र स्वार्थे यः प्रत्ययः भवति कौञ्जायन्यः इति रूपं जायते। एवम् अत्र न्यादयः तद्राजः इत्यत्र बहुत्ववीक्षायाम् तद्राजस्य बहुषि इत्यनेन लुकिसति कौञ्जायनाः इति रूपं ब्राध्नायनाः इति रूपं बहुवचने भवति। अत्र गोत्रे कुञ्जादिभिः स्फे इत्यत्र गोत्रीति इत्यस्य किं तात्पर्यं कुञ्जस्य अपत्यम् अनन्तरं कौञ्जी अत्र गोत्रापत्ये पत्ये अत्र अनन्तरापत्ये अत्र प्रयोगः वर्तते न कौञ्जी कौञ्जायनः कौञ्जायनः इति न भवति। एक वचन द्विवचनयोः सति शिष्टत्वात् इत् स्वरेण भवितव्यम्। एक वचन द्विवचन शिष्टत्वात् नीत स्वरेण अर्थात् इत्यादि नित्यम् इति सूत्रेण आदिदात्तः करणीयः। बहुजन कौञ्जायनः इत्यत्र परमपि इत स्वरं त्यक्त्वा चित स्वरम् एव चितः अन्तोदात्तः इत्यनेन अन्तोदात्तता स्यात्। गोत्राधिकारः श्रीवादिभ्यो अणि इति यावत् अत्र गोत्राधिकारः वर्तते। कुञ्जगणे केषां शब्दानां पाठः वर्तते इति विषये तत्र चिन्तयति काशिकाकारः। कुञ्ज ब्रह्न शंख भस्मन गण लोमन शठ शाक शाकट शुंडा शुभ विपास स्कंद स्तंभ एते शब्दाः अत्र एतद्गणे पठिताः सन्ति। तो अयं विचारः अत्र समागतः तस्मिन् सूत्रे काशिका ग्रंथ दृष्ट्या। अधुना तावत् विचार्यते भाष्यकार दृष्ट्या कीदृशः विचारः अत्र भवति। गोत्रे कुञ्जादिभ्यश्च भय इति सूत्र विषये पूर्वमेव भाष्यकारः कथयति किमर्थश्चकारः। अत्र चकारः किमर्थः वर्तते अथवा तस्य किं प्रयोजनं वर्तते। चकारः यत्र इत्संज्ञकः भवति तत्र चितः इति सूत्रेण अन्तोदात्तता भवति इति तस्य तात्पर्यम्। अतएव अत्र भाष्यकारः कथयति स्वरार्थः चितः अन्तः उदात्तः भवति इति अन्तोदात्तत्वं यथा स्यात् एतदर्थम् अत्र चकारः भवति। एतत् तात्पर्यकम् वाक्यम् उक्तवान् स्वरार्थः चितो अन्तः उदात्तो भवति इत्यन्तोदात्तत्वं यथा स्यात् इति भाष्यग्रन्थः वर्तते। तर्हि यदा चकारः अत्र स्वरार्थः वर्तते तर्हि चिता इति सूत्रेण तो दात्तता स्यात्। किन्तु यकारोऽपि अत्र अस्ति। स्फै इत्यत्र चकारोऽपि इति संज्ञकः यकारोऽपि इति संज्ञकः। यकारेणापि स्वरव्यवस्था भवति चकारेणापि स्वरव्यवस्था भवति। यकारः यत्र संज्ञः तर्हि आद्युदात्तता भवति। यत्र चकार इति संज्ञकः भवति तर्हि तत्र अन्तोदात्तता भवति। एक कालावच्छेदेन अन्तोदात्तत्वम् आद्युदात्तत्वं कथं तत्र रूपद्वयं स्यात् स्वरूपद्वयं स्यात् इति जिज्ञासामिच्यते। अथ यकारः किमर्थः। चितः चेत् चकारः चेत् स्वरार्थः वर्तते तर्हि यकारः किमर्थः इति प्रश्नः उच्यते भाष्यकारेण। यकारः वृद्ध्यर्थः। यत् इति तत् यकारः इति संज्ञकः भवति चेत् तर्हि अत्र आदिवृद्धिर्भवति तर्हि ते शचामादेः इति सूत्रेण अत्र वृद्ध्यर्थम् अत्र यकारः कृतः वर्तते। इणिति वृद्धिर्यथा स्यात् अत्र वृद्धिर्भवति। इणिति इति वृद्धिर्यथा स्यात् एतदर्थम् अत्र वर्तते। एकेन ककारेण उभयं सिद्धम्। अत्र ककारस्य इति संज्ञां करोतु। ककारेण उभयं स्यात् अन्तोदात्ततापि स्यात् आदिवृद्धिपि स्यात्। तर्हि कुञ्जादिभ्यस् फक् इति करोतु। कथं फै इति करोति स्फै इति करोति भवान्। यकारः वृद्ध्यर्थः इणिति वृद्धिः ककारेण उभयं सिद्धम्। अवश्यमत्र विशेषणार्थः अन्य अनुबन्धः कर्तव्यः। अवश्यमत्र विशेषणार्थः अन्य अनुबन्धः कर्तव्यः। अन्य अनुबन्धः को विशेषणेन अर्थः भ्रातस्फयोरस्त्रियाम् इति। अत्र फै इति इत्यस्य स्फै इत्यस्य विशेषणार्थः अयम् अनुबन्धः अत्र करणीयः। फक् इति उच्यमाने नाडानः अत्रापि प्रसज्यते। फक् इति उच्यते तर्हि नाडानः इत्यत्रापि प्रातस्फयोरस्त्रियाम् इति सूत्रस्य प्रवृत्तिः स्यात्। अतः अत्र स्फै इत्येव कथनीयं फक् इति न कथनीयम्। अन्यथा नाडानः इत्यत्र दोषः स्यात्। अथापि फै इत्युच्यते। फक् इति उच्यते तर्हि नाडानः इत्यत्रापि प्रातस्फयोरस्त्रियाम् इति सूत्रस्य प्रवृत्तिः स्यात्। अतः अत्र स्फै इत्येव कथनीयं फक् इति न कथनीयम्। अन्यथा नाडानः इत्यत्र दोषः स्यात्।
एवमपि आश्वायनः अत्रापि प्रसज्येत यदा फै इत्युच्यते तस्मात् चकारः एव कर्तव्यः चकारो कर्तव्यः यकारोपि कर्तव्यः चकारः करणीयः अन्तोदात्तव्यं यथा स्यात् चकारे च इदानीं विशेषणार्थे क्रियण अवश्यं वृद्ध्यर्थः अन्य अनुबन्धः कर्तव्यः स च यकारः एव कर्तव्यः इति एवं रूपेण अत्र चकारोपि कृतः अथ च फकारो यकारोपि कृतः अपि च तत्र सूत्र भेदोपि न भवति स्फै इत्युक्ते अतः अतएव भाष्यकारः कथयति स च यकारः एव कर्तव्यः सूत्र भेदो मा भूत् सूत्र भेदः कदा स्यात् यदा ककारः तत्र कृतः स्यात् अतः सूत्र भेदोपि न भवति पुनः अत्र प्रश्नः भवति अथ क्रियमाणेऽपि चकारे अन्तोदात्तत्वं न प्राप्नोति यदा चकारः क्रियते तर्हि अन्तोदात्तत्वं न स्यात् कथं न स्यात् परत्वात् इनित् इत्यादि उदात्तं प्राप्नोति यकारस्य अनुबन्धस्य तत्र सत्त्वात् इनित्यादिरेत्येति सूत्रं चिता इति सूत्रं प्रभयात् अत्र अन्तोदात्तत्वं कुर्यात् तर्हि कथं भवान् इत्थम् उच्यते चित्करण सामर्थ्यात् अन्तोदात्तत्वं भविष्यति अर्थात् अत्र चित्करणं यत् वर्तते तर्हि चित्करण सामर्थ्यात् अनन्यार्थत्वाच्च अत्र चित्स्वरः इत स्वरं बाधेत अत्र चित्करण सामर्थ्यात् अन्तोदात्तत्वं भविष्यति इत करण सामर्थ्याद्यत्वं प्राप्नोति अस्ति अन्यत् इत करणे प्रयोजनम् इत करणस्य प्रयोजनं तत्र आदिवृद्ध्यर्थं तत्र कृतं वर्तते तत्र चारितर्थत्वात् अत्र इत करणस्य मंद प्रवृत्ति स्यात् अतः इत करणं प्रबाध्य चित् स्वरेण चित् तत्र चित् स्वरः एव अन्तोदात्तः एव स्यात् अन्यत् न स्यात् यतोहि वृद्ध्यर्थः यकारः वर्तते चित् करणेऽपि तर्हि अन्यत् प्रयोजनं वर्तते किं विशेषणार्थश्चकारः वर्तते शक्यात्र विशेषणार्थः अन्यः अनुबन्धः आसङ्क्तुम् अन्यः अनुबन्धः अत्र विशेषणार्थः तत्र आसङ्क्तुम् शक्यः तत्र चकारानुरोधात् अन्तोदात्तत्वं तत्र भविष्यति वृद्ध्यर्थोऽपि तर्हि अन्यः शक्यः अनुबन्धः आसक्तुं वृद्ध्यर्थोऽपि तत्र अन्यः यद्यपि कर्तुं शक्यते तत्र यकारानुरोधात् आदिदत्वं प्राप्नोति एवं तर्हि स्वरे योग विवाहः करिष्यते कथं योग विवाहः करिष्यते चितः अन्तोदात्तः भवति ततः तद्धितस्य चितः अन्तोदात्तः भवति तद्धि चितः अन्तोदात्तः भवति किमर्थ इदं परत्वात् इनिति आद्युदात्तत्वं प्राप्त तद्वाधनार्थम् नित्यादिनित्य सूत्रेण यदा आद्यत्वं तस्य वादनार्थम् अत्र तद्धितस्य इत्यत्र अनुवृत्तिं कृत्वा चितः इति सूत्रम् आदाय तद्धितस्य चितः अन्तोदात्तः एव भवति एवं रूपेण तत्र विज्ञाप्यते ततः कितः इति कितः तद्धितस्य अन्तः उदात्तः भवति एवं रूपेण अत्र एतस्य व्याख्यानं जायते तेन नित्यादिनित्य सूत्रं प्रबाद्य तद्धितस्य चितः अन्तोदात्तः भवति इत्यर्थं तत्र तद्धितस्य इत्यस्य अनुवृत्तिं विधाय अत्र तथा प्रयोगः कर्तुं शक्यते तेन न कश्चन दोषः भवति अग्रे तावत् तत्र भाष्यकारः पुनः आक्षेपति किं पुनरत्र स्वरार्थेन चकारेण अनुबन्धेन यावत् फयान्तात् यो विधीयते अत्र चकारेण अनुबन्धेन किं तात्पर्यं यतोहि अत्र फय प्रत्यान्त पुनः यः प्रत्ययः विधीयते अर्थात् यहाँ तत्र आदि भवति यकारः अत्र भवति तस्य ध्यानं तु भवति तेन तत्र नित्यादिनित्य आदि तेन तु स्यादेव पुनः अत्र चकारानुबन्धस्य का आवश्यकता वर्तते इति प्रश्नः तात्पर्यम् इदं वर्तते स्फै इत्यनेन चकारः भवान् करोति किमर्थं स्वरार्थं यकारः किमर्थं करोति तत्र आदिवृद्ध्यर्थं किन्तु यदा स्फै प्रत्ययान्तात् यदा अत्र कौञ्जायन्यः इत्यत्र यः प्रत्ययः भवति य इति यकारः पूर्वं वर्तते यकारः पश्चात् वर्तते तो एवं रूपेण यः प्रत्ययः भवति तेन तु आदिदातता तस्यैव स्यात् तर्हि अत्र चकार ग्रहणस्य न किमपि प्रयोजनं सिद्ध्यति उच्यते बहुषु लोपे कृते अन्तोदात्तं यथा स्यात् बहुत्व विवक्षायां यदा तत्र लोपः भवति यः प्रत्ययस्य तदा अन्तोदात्तं कौञ्जायनः इत्यस्य स्यात् एतदर्थं तत्र यतोहि तत्र तद्राजार्थसंज्ञकस्य यः प्रत्ययस्य
बहुत्व विवक्षायां तत्र लुग् भवति इति कृत्वा कौञ्जायन्यः कौञ्जायन्यौ कौञ्जायनाः। तो कौञ्जायनः इत्यत्र बहुत्व विवक्षायां तत्र अन्तोदात्तता स्यात्। कौञ्जायन्यः कौञ्जायनेत्र भवतु नाम आदिदात्तत्वं, किन्तु बहुत्व विवक्षायां यत् कौञ्जायनः इत्यत्र अन्तोदात्तर्थम् अत्र चकारग्रहणम् आवश्यकम् इति एतस्य तात्पर्यं वर्तते। ये केचित् द्वैकयोः फ्ययं विदधति बहुषु च फकं केचित् फयान्तात् यम्, अर्थात अत्र त्रयः पक्षाः वर्तन्ते। कश्चन एवं भूतः करोति अत्र द्वित्वविवक्षायाम् एकत्वविवक्षायां फ्ययं फ्यय प्रत्ययः भवति। तो फ्यय प्रत्यय इति कृत्वे अत्र कौञ्जायन्यः कौञ्जायनु इति स्यात्। बहुत्वविवक्षां केवलं फक् प्रत्ययः भवति, तेन कौञ्जायनः इति भवति। केचित् फयन्तात् यम् कथयन्ति, अर्थात स्फय प्रत्ययान्त य प्रत्ययः भवति। तर्हि त्रिषु अपि अवस्थासु प्रयोगाणां सिद्धि भवितुमर्हति। फलतः अत्र किम् उचितं वर्तते इति विषये भवान् वदति इति प्रश्नः भवति भाष्यकारदृष्ट्या। किमत्र न्याय्यम् उच्यते यवचनमेव न्याय्यम्, अर्थात पूर्वं स्फय प्रत्यय अनन्तरं तद्राजसंज्ञकस्य एकत्व विवक्षायां द्वित्व विवक्षायां तत्र स्फय प्रत्ययान्तात् य प्रत्ययः इत्येव न्यायं वर्तते। तत्र द्वित्व विवक्षायां एकत्व विवक्षायां स्फय प्रत्यये सति बहुषु च फक् प्रत्यये कृते कौञ्जायनानाम् अपत्यं माणवकः कौञ्जायन्यः कौञ्जायन्यौ इति स्यात्। तो केन यह शब्दः श्रूयेत, तत्र यह शब्दः तत्र कथं श्रूयेत? द्वेकोरित्यमाने न प्राप्नोति। एवं कौञ्जायन्यस्य अपत्यं बहवः माणकाः कौञ्जायनाः केन यह शब्दो न श्रूयेत द्वेकोरित्यमानः प्राप्नोति। एवं रूपेण तत्र विचारः कश्चन गतः यथा द्वित्वविवक्षायाम् एकत्वविवक्षायां स्फय प्रत्ययः भवति, अन्यत्र तु यः प्रत्ययः न भवति, तस्य लुग् भवति इति विषये तत्र यच्चिन्तनं वर्तते तस्य समाधानं किं स्यात्? तत्र उच्यते तदेतत् कथं कृत्वा ञवचनं जायो भवति इति प्रश्नः इति विषये तत्र उच्यते यदि तन्नास्ति आपत्यं वा गोत्रं परम प्रकृतेश्चापत्यः आपत्यात् जीवत वंश्यात् स्वार्थी द्वितीयः युवसंज्ञकः स च स्त्रियाम् एको गोत्रग्रहणानर्थक्यं च बहुवचन लोपिष सिद्धम् इति भाष्यकथनमस्ति। एतस्याः भाष्यपङ्क्तेः तात्पर्यं किमस्ति? यदि तन्नास्ति इत्यस्य किं तात्पर्यं? यदेतत् कथं वचनं जायो भवति यत् तन्नास्ति यदा इत्थं न स्वीकरोति। किं न स्वीकरोति? आपत्यं वा गोत्रम्। तत्र अपत्यस्य अपत्यं गोत्रं भवति तात्पर्यम्। परम प्रकृतिश्च अपत्यः, परम प्रकृतिः यथा अत्र नड इति भवति, नडस्य अपत्यं पुमान् नाडिः इति, नडस्य गोत्रापत्यं नाडायनः इति जायते। तो आपत्यात् जीवत वंश्यात् स्वार्थे यदा द्वितीयः प्रत्ययः भवति तदा तस्यैव संज्ञा भवति। अर्थात् तत्र अपत्यः अपि जीवति, अपत्यं यत् पुत्रादिकं तदपि सोऽपि जीवति, तस्य अनन्तरापत्यं सः वर्तते सोऽपि जीवति, यस्य सः गोत्रापत्यं वर्तते सोऽपि जीवति। तत्र एतयोः द्वयोः जीवितयोः तत्र यः तत्र वर्तते तत्र प्रपितामहः तस्मिन् जीवति। अतएव अत्र युवसंज्ञः स च सचेष्यां एकः गोत्रग्रहणानर्थक्यं च। अतः एकः गोत्रग्रहणानर्थक्यं च एको गोत्र एक विषये एकः गोत्रग्रहणम् अर्थ अनर्थकं भवति। गोत्रग्रहणम् अनर्थकं च बहुवचन लोपे सिद्धं, बहुवचन लोपे सति तस्य सिद्धिर्भवति। तो सति ही तस्मिन् द्वयोरपि स्फै सति बहुश च फकि सति दोषो न भवति। तो सति च तस्मिन् द्वयोः फ्यै बहुश च फक् यदा तत्र द्वयोः वर्तन्ते तत्र एकत्वविवक्षायां द्वित्वविवक्षायां फ्यै प्रत्यये कृते सति
बहुतविधः फक् प्रत्यये कृते दोषो न भवति तत्र कौञ्जायनानाम् अपत्यं माणवकः इति विगृह्य कुञ्जशब्दात् द्वयोः उत्पत्तिर्भवति कौञ्जान्यः कौञ्जान्यौ कौञ्जान्यस्य अपत्यं माणवकः इति यदा विग्रहः क्रियते तर्हि कुञ्जशब्दात् बहुषु उत्पत्तिर्भवति कौञ्जायनः एवं रूपेण फय प्रत्यय तत्र एकत्व विषय बहुत्व विषय द्वित्व विषय बहुत्व विषय फक् प्रत्ययमादाय तथा कर्तुं कार्यं शक्यते इति यद्यपि एवं रूपेण विधानम् अत्र तस्य कृतं वर्तते अतः अत्र य वचनम् अत्र तथा आवश्यकं नास्ति इति अनेन सूच्यते तथापि तत्र भाष्यकारेण यत् कृतं वर्तते वस्तुतः तत्र पाणिनिमतस्यैव पोषणं वर्तते गोत्रिवलति इत्येतत् तस्मिन् विषये व्याख्यातं वर्तते कुञ्जशब्दात् यूनि स्फै प्रत्यये फक् इति कृते स्वार्थिकस्य च इयः लुकि कृते अत्र यथा इष्टसिद्धिः अत्र भवितुमर्हति किन्तु अत्र भगवता भाष्यकारेण अत्र यः पक्षः पूर्वम् उत्थापितः तस्य विषये एव अत्र किञ्चिदुच्यते भाष्यकारेण अतः अत्र स्फै प्रत्ययम् अकृत्वा तथा करणीयम् इति उच्यते किन्तु भाष्यकारः पूर्वमेव कथितवान् स्फै इत्यत्र चकारस्य विशेषणार्थः चकारः आवश्यककृत् वर्तते अत्र स्फै इत्येव करणीयम् एकत्वविवक्षायां द्वित्वविवक्षायां च यौ प्रत्यये कृते से कौञ्जान्यः कौञ्जानि इति सिद्ध्यतः एवं रूपेण एतत् सूत्रस्य भूयान् विचारः अत्र सञ्जातः सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।